शनि मंगलस्तोत्रम् मंदः कृष्णनिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुदसितौ मित्रे समश्चांगिरः स्थानं पश्चिम दिक् प्रजापति यमौ देवौ धनुश्यासनः शत्रिस्तः शुभकृच्छनि रविसुतः कुर्यात् सदा मंगलम् आवाहनम् न जानामि न जानामि विसर्जनम् पूजाम् नैव हि जानामि क्षमस्व परमेश्वर मंत्रहीनम् क्रियाहीनम् भक्तिहीनम् सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे कूर्णनीलाञ्जन प्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम् ॐ अनया पूजया शनैश्चरः प्रियताम् ॐ मन्दाय नमः ॐ घटनाथाय नमः ॐ शनैश्चराय नमः ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः इति श्री शनिमङ्गलस्तोत्रम् सम्पूर्णम्।